ओम श्री गुरुभ्यो नमः। हरि ओम। नमस्ते चिल्ड्रन। नम्बर इनकी ग्रामर पगदीले डिक्लेंशन ऑफ तत् शब्दास पाक पोर एलारो तिरुम्ब चोल्ल दकारांद पुल्लिंगः दकारांद पुल्लिंगः तत् शब्दः तत् शब्दः दकारांद पुल्लिंगः तत् शब्दः दकारांद पुल्लिंगः तत् शब्दः सह तौते तम तौतान तम तौतान तम तौतान तेन ताभ्याम तैहि तेन ताभ्याम तैहि तेन ताभ्याम तैहि तस्मै ताभ्याम तेभ्यः तस्मै ताभ्याम तेभ्यः तस्मै ताभ्याम तेभ्यः तस्मात् ताभ्याम तेभ्यः तस्मात् ताभ्याम तेभ्यः तस्य तयोः तेषां तस्य तयोः तेषां तस्य तयोः तेषां तस्मिन् तयोः तेषु तस्मिन् तयोः तेषु। इदु पुल्लिंग शब्द। अडुत्तु पाक्करदु इदिले तत्तुल स्त्रीलिंग शब्द दकारांद स्त्रीलिंगः तत् शब्दः दकारांत स्त्रीलिंगः तत् शब्दः दकारांत स्त्रीलिंगः तत् शब्दः सातेताः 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 तामतेताः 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 तया ताभ्यां ताभिः तया ताभ्यां ताभिः तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्यै ताभ्यां ताभ्यः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्याः तयोः तासां तस्याः तयोः तासु तस्यां तयोः तासु तस्यां तयोः तासु तस्यां तयोः तासु सातेताः तामतेताः तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्यां तयोः तासु पुल्लिङ्गल सह तौते तं तौतान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु। अर्थात् न्यूट्रजन् दकारांत नपुंसकलिंगः तत्शब्दः दकारांत नपुंसकलिंगः तत्शब्दः तत्तेतानि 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 तेन ताभ्यां तैः तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्य तयोः तेषां तस्मिन् तयोः तेषु तस्मिन् तयोः तेषु। दकारांत अश्वत् शब्दः त्रिषु लिङ्गेषु समानरूपः दकारांत अश्वत् शब्दः त्रिषु लिङ्गेषु समानरूपः अहम् आवां वयम् अहम् आवां वयम् माम्मा आवाम्नौ अस्मान्नः
माम्मा आवाम्नौ अस्मान्नः मया आवाभ्याम् अस्माभिः मया आवाभ्याम् अस्माभिः मह्यं मे आवाभ्याम्नौ अस्मभ्यम्नः मह्यं मे आवाभ्याम्नौ अस्मभ्यम्नः मत् आवाभ्याम् अस्मत् मत् आवाभ्याम् अस्मत् मम मे आवयोः नौ अस्माकं नः मम मे आवयोः नौ अस्माकं नः मयि आवयोः अस्मासु मयि आवयोः अस्मासु अर्थात् दकारान्त युष्मत् शब्दः त्रिषु लिङ्गेषु समान रूपः दकारान्त युष्मत् शब्दः त्रिषु लिङ्गेषु समान रूपः त्वं युवां यूयम् त्वं युवां यूयम् त्वां त्वा युवां वां युष्मान् वः त्वां त्वा युवां वां युष्मान् वः त्वया युवाभ्यां युष्माभिः त्वया युवाभ्यां युष्माभिः तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः त्वत् युवाभ्यां युष्मत् त्वत् युवाभ्यां युष्मत् तव ते युवयोः वां युष्माकं नः तव ते युवयोः वां युष्माकं नः त्वयि युवयोः युष्मासु त्वयि युवयोः युष्मासु மற்றவற்றை அடுத்த வகுப்பில் பார்ப்போம் நன்றி